अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्राणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये श्रीमते रामानुजाय नमः। श्रीमते रामानुजाय नमः। वर्णिवेशरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। वेदास्तोतुं प्रवृत्ता यदनवधिगुणानन्दमालक्ष्य दूरात् प्रत्यावर्तं स्थितिलयमखिलस्यास्य येनामनन्ति स्थाने दिव्येक्षरे यो निवसति सततं नित्यमुक्तानुषुप्तः। स्थाने दिव्येक्षरे यो निवसति सततं नित्यमुक्तानुषुप्तः सोऽयं कृष्णः कृपालुः स्वयमवति निजान् स्वामिनारायणो नः। विश्वात्मानमनन्तं व्याकृतदेवादिविविधभेदं तं कल्याणगुणनिकेतं कृष्णं वन्देऽक्षराक्षरातीतम्। श्रुतिशितसां स्मृत्वा चरणसरोजे सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामहमधुना तनोभि विवृतिं सुबोधिनीं सरलां स जयति विश्वव्यापी कर्मभिरखिलैः समाराध्यः अनवद्यमङ्गलगुणो विचित्तशक्तिश्रुतश्रुतिषु असौ यः पुरुषः पूषा येन व्याप्तमिदं जगत् स ईशः सत्यधर्मैकदृष्टयेन स्तवोह्यात्। ಗೋಪಾಲಾನಂದ ಸ್ವಾಮಿ ವಿರಚಿತ ಸುಬೋಧಿನಿ ಭಾಷ್ಯ ಸಹಿತ ಈಶಾವಾಸ್ಯೋಪನಿಷದ ಅಧ್ಯಯನೆ ಅದ್ಯ ದ್ವಿತೀಯೋ ಮಂತ್ರಃ। ಸಭಾಷ್ಯಂ ಪ್ರಥಮಮಂತ್ರಸ್ಯ ಅಧ್ಯಯನಂ ಯಥಾಶಕ್ತಿ ಕೃತಂ ಇದಾನೀಂ ದ್ವಿತೀಯೋಯಂ ಮಂತ್ರಃ। ಕುರ್ವನ್ನೇವೇಹ ಕರ್ಮಾಣಿ ಜಿಜೀವಿಷೇಚ್ಛತಗುಂ ಸಮಾಹ ಏವಂ ತ್ವಯಿ ನಾನ್ಯಥೇತೋಸ್ತಿ ನ ಕರ್ಮ ಲಿಪ್ಯತೆ ನರೇ। ಕರ್ಮಾಣಿ ಕುರ್ವನ್ನೇವ ಇಹ ಶತಂ ಸಮಾಹ ಜಿಜೀವಿಷೇತ್। ಇತಃ ಅನ್ಯಥಾ ನ ಅಸ್ತಿ। ಏವಂ ತ್ವಯಿ ತ್ವಯಿ ಏವಂ
इतः अन्यथा न अस्ति। नरे कर्म न लिप्यते। एवं त्वयि नरे कर्म न लिप्यते। इतः अन्यथा न अस्ति। शतं समाः समे संवत्सरे। समशब्दः संवत्सरपर्यायः वर्षपर्यायः। शतं समे समाः शतं संवत्सराः शतवर्षाणि इत्यर्थः। शतम् इति तु प्रायिकवचनं। तस्य अयमभिप्रायः यावज्जीवम् इति। यावत् कालं जीवति तावत् त्वं कर्माणि कुर्वन्नेव जिजीविषेत्। त्वया जिजीविषेत्। त्वं जिजीविषेत्। त्वं किमर्थमिति त्वं तु मुमुक्षुः। मोक्तुम् इच्छुः। संसारबन्धात् विमोक्तुम् इच्छुः। शतं समाः कर्माणि कुर्वन्नेव जिजीविषेत्। यद्यपि मुमुक्षुः तथापि इत्यर्थः। मुमुक्षुरपि इत्यर्थः। यद्यपि मुमुक्षुः विद्यायाम् अधिकृत अधिकारी, विद्यायामेव निवसति, सद्विद्यायामेव विदज्ञाने उपासने परमपुरुषस्य विद्यायामेव परमपुरुषस्य ध्याने अनुध्याने अनुसन्धाने एव निवसति। विद्यायां विद्यमानः अपि ब्रह्मोपासने अपि निरतः अयं ब्रह्मोपासननिष्पत्त्यर्थम्। उपासनं निष्पन्नं भवेत् खलु, निशेषेण उत्पन्नं भवेत्। स्वस्मिन् विद्यायाः पूर्णरूपेण प्रकाशः भवेत्। तदर्थं कर्माणि कुर्वन्नेव जिजीविषेत्। तत्र अन्वयः। क्रियमाणे तस्मिन् कर्मणि फले इच्छा न भवेत्। फले रतिः न भवेत्। फले संधिः अभिसंधिः अभितः संधिः। फलेन सह कश्चन संधानविशेषः सम्बन्धविशेषः परितः अभितः फलेन सह येन केनापि प्रकारेण सम्बन्धः न भवेत्। अतः अभिसन्धिशब्दः तत्र प्रयुक्तः। फलाभिसन्धिरहितः सन् फलेन येन केनापि प्रकारेण सम्बन्धः न भवेत्। एतादृशमेव फलमिच्छामि तादृशमेव फलमिच्छामि फले सन्धिर्नास्ति यथा कथमपि तु तत् लभ्यते एव खलु इत्येवं रूपेणापि तेन सह सम्बन्धः न भवेत्। फलेन सह ईषदपि सम्बन्धो भवति यदि तर्हि पुण्यं वा पापं वा एषः अवाप्नोत्येव तद्भोगार्थं पुनरपि प्रकृतिमण्डले सम्बन्धम् अवाप्नोत्येव। अतः फले अभिसन्धिः कथमपि न भवेत्। अतः स्पष्टयन्ति भाष्यकाराः विद्यानिष्पत्तये कर्माणि फलाभिसन्धिरहितानि
कुर्वन्नेव लोके जिजीविषेत् कियत्पर्यन्तं शतगुं समाः यावज्जीवम् प्रायः शतवर्षपर्यन्तं मानवाः जीवन्ति कलौ युगे इति दृष्ट्या शतं समाः इत्युक्तं शतसंवत्सराः इति ततः प्रागपि भवति ततः अनन्तरमपि कुत्रचित् भवति अतः इतस्ततः भवितुमर्हति किञ्चित् शतं तु प्रायिकवचनम् इत्यर्थः अतः प्रायः 100 वर्षाणि जीवन्ति तावत्पर्यन्तं यावज्जीवम् इत्यर्थः मुमुक्षुणा अपि मुमुक्षुः अपि कर्माणि कुर्वन्नेव जीवेदित्यपि न जीवितुमिच्छेत् इच्छापि तादृशी एव भवेत् तदानीमेव प्रयत्नोपि तद्विषये तादृशी भवति अतः जिजीविषेत् इति सन्नन्तप्रयोगः कृतः लोके जिजीविषेत् यद्यपि जिजीविषेत् इति विधिः श्रूयते तथापि स्नात्वा भुञ्जीता इत्यत्र स्नाने इव कर्मानुष्ठाने विधिः योजनीयः जिजीविषेत् जीवेत् इत्यर्थी जीवितुमिच्छेत् इत्यर्थः इच्छायां विधिरस्ति खलु कर्म अनुष्ठाने विधिर्नास्ति इति कर्माणि कुर्वीत इति नास्ति कर्मणि विधिर्नास्ति अपि तु इच्छायां विधिरस्ति अतः विधिस्तु इच्छायामेव कर्मविधानं मत्र न क्रियते इति कदाचित् सन्देहः स्यात् अतः वदन्ति कर्म कर्तुमेव जीवितुमिच्छेदित्येवं रूपेण विद्यमानत्वात् तत्र तु मुख्यं कर्म इव तदर्थमेव जीवनं तदर्थमेव इच्छाया जीवितुमिच्छापि अतः अत्र जीवनेपि न विधा विधिः इच्छायामपि न विधिः प्रत्युत कर्मानुष्ठाने विधिः कर्माणि कुर्वन्नेव जिजीविषेदिति विद्यमानत्वात् तत्र कर्म कुर्वन् इत्यस्ति खलु कर्तव्यमस्ति खलु तत्रैव विधिः कथम् इति चेत् स्नात्वा भुञ्जीता इत्यस्ति भुञ्जीता इत्यत्र विधिरस्ति स्नात्वा इत्यत्र तु नास्ति भोजने एव विधिः इत्येवं रूपेण चिन्त्यते न एव स्नाने विधिः तदपि भोजनात् प्राक् स्नाने विधिः इत्यर्थः यथा भुञ्जीता इत्यत्र विधिः भोजने वर्तते चेदपि स्नाने एव तद्विधिः इत्येवं रूपेण अङ्गीकृत्य अन्वयः क्रियते तथा अत्रापि कुर्वन् जिजीविषेदित्येवं रूपेण प्रयोगे जिजीविषेत् इति इच्छेत् इति इच्छायाः अग्रे एव विधिप्रत्ययः वर्तते तथापि सः विधिप्रत्ययः यत् न इच्छायामन्वेति नापि जीवने अन्वेति प्रत्युत तत्पूर्वभावी कर्मणि अन्वेति कर्मानुष्ठानं कुर्वन्नेव जीवितुमिच्छेदित्येवं रूपेण विद्यमानत्वात् कर्मानुष्ठाने एव विधिः नाम कर्म कुर्वीत यावज्जीवं कर्म कुर्वीत शतगुं समाः कुर्वीत इत्येव तत्र विधानस्य भावः अतः अनुष्ठाने एव कर्मणि एव विधिः तदेव दर्शयन्ति जिजीविषेदिति विधिः श्रूयते तथापि स्नात्वा भुञ्जीता इत्यत्र स्नाने इव स्नाने यथा विधिः अन्वेति तथा कर्मानुष्ठाने विधिः योजनीयः
तो अहं तु मुमुक्षुः खलु मोक्तुमिच्छावान् कर्मणा किं मत्कृते इति कदाचित् संशयः स्यात्। अतः वदन्ति मयैवं त्वयि एवं त्वयि नान्यथेतोऽस्ति त्वयि एवम् अनिष्पन्नज्ञाननिष्ठे त्वयि विषयः विषये उक्तकर्मानुष्ठानमेव उचितम्। त्वयि विषये त्वद्विषये एवं त्वयि एवं रूपेण विद्यमाने त्वयि नाम मुमुक्षुः त्वं मोक्तुमिच्छावान् कर्मणा त्वत्कृते कोऽपि सम्बन्धो नास्ति, तथापि उपासनं विद्या न निष्पन्ना खलु, निशेषेण उत्पन्ना न, फलप्रापकरूपेण उत्पन्ना न। मोक्षरूप फलं यथा प्रापयेत् तथा निशेषेण संपूर्णरूपेण समुत्पन्ना न। तादृश संपूर्णरूपेण उत्पद्यर्थम् नाम विद्या एवं रूपेण फलीभूता भवेत्, तया विद्यया सद्विद्यया सदुपासनेन परमपुरुषस्य सतत उपासनेन मोक्षरूप फलस्य अवाप्तिः दिव्यधाम प्राप्तिरूप फलप्राप्तिः यथा भवेत् तथा विद्या बलिष्ठा भवेत् खलु। तदर्थम् इत्यर्थः विद्या निष्पत्तये। अतः स्पष्टयन्ति एवं त्वयि विद्यायां वर्तते मुमुक्षुः परन्तु विद्या निष्पन्ना नास्ति। अतः अनिष्पन्नज्ञाननिष्ठे त्वयि ज्ञाननिष्ठा पूर्णरूपेण निष्पन्ना नास्ति। ज्ञाने निष्ठा ज्ञानशब्दवाच्ये तस्मिन् परमपुरुषे ज्ञानस्वरूपे ज्ञानगुणके परमात्मनि निश्शेषेण स्थितिः निष्ठा सततम् अवस्थानम् क्षणमपि इतस्ततः न भवेत्। तथा तैलधारावदविच्छिन्नरूपेण ध्याननिष्पत्तये तादृशध्याननिष्पत्तिर्भवेत् खलु। एतावत्पर्यन्तं नाभूत् यद्यपि मुमुक्षु मध्ये मध्ये ध्यानं विच्छिन्नं भवति। अतः अनिष्पन्नज्ञाननिष्ठे त्वयि विषये उक्तकर्मानुष्ठानमेव उचितम्। यत् कर्मानुष्ठानं विहितं तत् त्वत्कृते उचितम् अपेक्षितं। तत् यावता मृत्युतरणं दोषतरणं दोषैः विमुक्तः न भवति तावता प्राप्ता विद्या अपि फलीभूता न भवति, निष्पन्ना न भवति, फले ग्रही स्वरूपा न भवति। अतः अनेके वयं मुमुक्षवः सततं परमपुरुषस्य अनुसन्धानं विविध उपासनादिकं साक्षात् भगवदनुसन्धानं ध्यानं निखिलं कुर्मः। तथापि
ಯಾವತ್ಪರ್ಯಂತಂ ವಿದ್ಯಾ ನಿಷ್ಪತ್ತಿಃ ನ ಭವತಿ ತಾವತ್ಪರ್ಯಂತಂ ಏತತ್ ಅನುಷ್ಠಾನಂ ಕರ್ಮ ವರ್ತತೆ ಖಲು ತತ್ ತ್ಯಕ್ತುಂ ನಾರ್ಹತಿ. ಅತಃ ಫಲಪ್ರಾಪ್ತಿಃ ಯದಾ ಶರೀರವಿಯೋಗಃ ಭವತಿ ತದನಂತರಮೇವ ಭವತಿ. ಅತಃ ತಾವತ್ಪರ್ಯಂತಂ ಶರೀರವಿಯೋಗಕಾಲಪರ್ಯಂತಂ ಯಾವಜ್ಜೀವಂ ಶತಂ ವರ್ಷಾಣಿ ಯಾವತ್ ಪೂರ್ಣಂ ಆಯುಃ ಕರ್ಮಾಣಿ ಕುರ್ವೀತ ವಿದ್ಯಾ ನಿಷ್ಪತ್ತಯೇ ಕುರ್ವೀತ. ಅತಃ ಏವಂ ತ್ವಯಿ ಇತಃ ಅನ್ಯಥಾ ನಾಸ್ತಿ ಉಕ್ತ ಪ್ರಕಾರಾತ್ ಪ್ರಕಾರಾಂತರಂ ನಾಸ್ತಿ. ಯೋಯಂ ಪ್ರಕಾರಃ ಪ್ರೋಕ್ತಃ ಕ್ರಮಃ ಪ್ರೋಕ್ತಃ ವಿದ್ಯಾ ನಿಷ್ಪತ್ಯರ್ಥಂ ಸತತ ಕರ್ಮಾನುಷ್ಠಾನಮಿತಿ ನಿತ್ಯ ನೈಮಿತ್ತಿಕ ಪ್ರಾಯಶ್ಚಿತ್ತಾದಿಕಂ ನಿಖಿಲಮಪಿ ಆಶ್ರಮೋಚಿತ ವರ್ಣೋಚಿತಾದಿಕಂಚ ನಿಖಿಲಮಪಿ ಅನುಷ್ಠೇಯಮೇವ ಇತ್ಯಾಕಾರಕಃ ಯಃ ಪ್ರಕಾರಃ ವರ್ತತೆ ಯಃ ಕ್ರಮಃ ವರ್ತತೆ ತದ್ವಿನಾ ಅನ್ಯಃ ಪ್ರಕಾರಃ ನಾಸ್ತಿ ಪ್ರಕಾರಾಂತರಂ ನಾಸ್ತಿ ಕ್ರಮಾಂತರಂ ನಾಸ್ತಿ ಅನ್ಯಃ ಕ್ರಮಃ ನಾಸ್ತಿ ಅನ್ಯಃ ಮಾರ್ಗಃ ನಾಸ್ತಿ. ಏವಂ ತ್ವಯಿ ಏವಂ ವಿಷಯೇ ತ್ವಯಿ ನಾಸ್ತಿ ಅನ್ಯಥಾ ನಾಸ್ತಿ ಇತಃ ಅನ್ಯಥಾ ನಾಸ್ತಿ ನಾನ್ಯಥೇತೋಸ್ತಿ ಇತಃ ಅನ್ಯಥಾ ನ ಅಸ್ತಿ. ಪ್ರಕಾರಾಂತರಂ ನಾಸ್ತಿ ಮುಮುಕ್ಷು ಮಾತ್ರೇಣ ನ ಸಹಸಾ ಜ್ಞಾನನಿಷ್ಠಾ ಸಿದ್ಧಿಃ ಇತ್ಯಭಿಪ್ರಾಯ. ಮುಮುಕ್ಷುರಸ್ತಿ ಇತ್ಯನೇನ ಜ್ಞಾನನಿಷ್ಠಾ ತು ಸಹಸೈವ ಸದೈವ ತದಾನೀಮೇವ ಸಮುತ್ಪನ್ನಾ ಭವತಿ ಇತಿ ತು ನ ನಿಯಮಃ. ಮೋಕ್ತುಮಿಚ್ಛಾ ಭವತಿ ಇತಿ ದೃಷ್ಟ್ಯಾ ಸಂಸಾರಾದ್ ವಿರಹಿತಃ ಆಶ್ರಮಪದಂ ಪ್ರಾಪ್ಯ ಕಾಷಾಯಾಂಬರಂಚ ಅವಾಪ್ಯ ದೀಕ್ಷಾದಿನ ಸಂಸ್ಕೃತಃ ಅಪಿ ಜ್ಞಾನನಿಷ್ಠಾ ಆಗತಾ ಇತಿ ತು ನ. ಜ್ಞಾನೇ ನಿಷ್ಠಾ ಜ್ಞಾನೇ ನಿಶೇಷೇಣ ಸ್ಥಿತಿಃ ನಿಷ್ಠಾ. ಜ್ಞಾನೇ ಜ್ಞಾನಸ್ವರೂಪೇ ಜ್ಞಾನಗುಣಕೆ ಪರಮಪುರುಷೇ ನಿಶೇಷೇಣ ಏಕಂ ಕ್ಷಣಮಪಿ ಕಿಂಚಿದಪಿ ಅನ್ಯತ ನ ಭವೇತ್ ತಥಾ ತತ್ರ ಸ್ಥಿತಿಃ ಸತತಂ ಪರಮಪುರುಷೇ ಸ್ಥಿತಿಃ ಅನುಸಂಧಾನಂ ಸತತ ಅನುಸಂಧಾನಂ ಸತತಂ ಧ್ಯಾನಂ ತೈಲಧಾರಾವದ ವಿಚ್ಛಿನ್ನರೂಪೇಣ ವಿಚ್ಛಿತ್ತಿಃ ಏವ ನ ಭವೇತ್ ತಥಾ ಪರಮಪುರುಷೇ ನಿಶೇಷೇಣ ಅವಸ್ಥಾನಂ ನಿಷ್ಠಾ ನ ನಿಷ್ಪನ್ನಾ ಭವತಿ. ಮುಮುಕ್ಷುರಭೂದಿತ್ಯನೇನ ನಿಷ್ಪನ್ನಾ ಭವತಿ ನಿಷ್ಠಾ ಇತಿ ತು ನಾಸ್ತಿ. ಅತಃ ಕುರ್ವನ್ನೇವೇಹ ಅತಯೇವ ಏತಸ್ಮಿನ್ ಸಂಪ್ರದಾಯೇ ಪ್ರಾಪ್ತದೀಕ್ಷೇಣಾಪಿ ಸಾಧುನಾ ಸತತಂ ಸ್ವೀಯಂ ಕರ್ಮಾನುಷ್ಠಾನಂ ಕರ್ತವ್ಯಮೇವ ಇತ್ಯೇವಂ ರೂಪೇಣ ವಿಧಿ. ಆಪ್ರಾತಃ ರಾತ್ರಿಪರ್ಯಂತಂ ಶಯನಾತ್ ಪ್ರಾಕ್ಷಣಪರ್ಯಂತಮಪಿ ಯಶಃ ಸತತಂ ಕ್ರಿಯಾಯಾಂ ಕರ್ಮಣಿ ಸೇವಾಯಾಂ ಸಮಾಜಸೇವಾಯಾಂ ರಾಷ್ಟ್ರಸೇವಾಯಾಂ ಶಾಸ್ತ್ರಸೇವಾಯಾಂ ಭಗವತ್ಸೇವಾಯಾಂ ಭಗವತಃ ದಿವ್ಯಮಂಗಲವಿಗ್ರಹಸೇವಾಯಾಂ ಭಗವತಃ ಭಾಗವತಸ್ಯ ಚ ಸೇವಾಯಾಂ ಭಾಗವತಾನಾಂಚ ಭಕ್ತಾನಾಂ ಸೇವಾಯಾಂ ಯಶಃ ಸತತಂ ನಿರತೋ ಭವೇತ್. ತದಾನೀಮೇವ ಏತಸ್ಯ ಪಾಪಾದಿಕಂ ವಿಗಲಿತಂ ಭವತಿ ಪಾಪಂ ಕ್ಷೀಣಂ ಭವತಿ.
क्षीणपापः निःशेषेण क्षीणपापः एव एषः उपासनस्य कृते अधिकारी भवति। यद्यपि मुमुक्षुः तथापि कुर्वन्नेव कर्माणि। अग्रे वक्ष्यति उपासनं सिद्धं भवति चेदपि कुर्वन्नेव भवेत्। लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। गीतायामपि उपदिशति। कर्मानुष्ठानस्य त्यागार्थं तु कदापि कुत्रापि कस्यामपि अवस्थायाम् अवकाशो नास्ति। यावज्जीवम् इत्युक्तत्वात्, शतकं समाः इत्युक्तत्वात्। श्रुत्यनुगुणं विधानानुगुणं कर्मत्यागस्य कृते अवकाशो नास्ति। यतः स्पष्टयन्ति उक्तप्रकारम् अन्यथा नास्ति। मुमुक्षुमात्रेण सहसा ज्ञाननिष्ठा सिद्धिः न भवति। तत्कर्मण्येवाधिकारस्ते। मा फलेषु कदाचन। कर्म करोति चेत् कृतस्य कर्मणः फलं तु भोक्तव्यम्। अग्निहोत्रादिकं करोति तर्हि स्वर्गप्राप्तिः भवेदेव। स्वर्गं गच्छति, इन्द्रादिलोकसुखम् अनुभुङ्क्ते, क्षीणे पुण्ये पुनः मर्त्यलोकं विशन्ति इति स्यात् खलु। कर्मण्येव अधिकारः ते, फलेषु न। नाम फल अभिसन्धिरहित कर्मसु तव अधिकारः। फलसम्बन्धरहित, फले सम्बन्धः न भवेत्। स्वर्गप्राप्त्यादिरूपफले सम्बन्धो भवति चेत् स्वर्गं प्राप्नोति, तत् सुखादिकं भुङ्क्ते, पुनः मर्त्यलोकप्राप्तिः संसारलोकप्राप्तिः इत्येव स्यात्। अतः स्पष्टयन्ति यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः। आत्मरतिरेव स्यात् आत्मतृप्तश्च मानवः। तस्य कार्यं न विद्यते। आत्मनि एव रतिः, आत्मनि एव तृप्तः, अन्यत् किमपि नास्ति। एवं रूपेण सः सतत अनुसन्धानशीलः प्रपन्नः परमैकान्ती भक्तः, एक एव अन्तः तस्य। तादृशः अयं भक्तः एवं रूपेण आत्मतृप्तः आत्मरतिः, तस्य तु किमपि कार्यं न विद्यते। कर्मणि सम्बन्धो नास्ति। परन्तु मुमुक्षुः त्वं तु तादृशो नास्ति। मुमुक्षुः त्वं तु तादृशः न असि। अतः त्वया तु कर्तव्यम्। कुर्वन्नेव जिजीविषति। यद्यपि आत्मरतिः आत्मतृप्तः तत्रैव विद्यमानः, तस्य कार्यं न विद्यते इति स्थितौ वर्तते, तथापि तेनापि अनुष्ठेयमेव इत्येव पुनः गीता वक्ति। लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। आत्मतृप्तेनापि लोकसंग्रहार्थं कर्तव्यं चेत् त्वं तु केवलं मुमुक्षुः। मोक्ष इच्छा वर्तते, तदर्थं प्रयत्नरतो वर्तते। मुक्तस्तु न। आत्मरतिः आत्मतृप्तः इत्येवं रूपेण तु नास्ति। अतः त्वया तु सततम् आश्रमोचितं, वर्णोचितं, स्थानोचितं, दायित्वोचितं, सत्संप्रदायोचितं च निखिलं कर्म सततम् अनुष्ठेयमेव।
अतः वदति न त्वादृशानाम् आत्मतृप्ताः आत्मनि विद्यमानाः तेषां कृते तु कदाचित् कर्मणि सम्बन्धो नास्ति, परन्तु त्वादृशानां तु कर्मणि सम्बन्धः मुमुक्षूणां कृते तु अस्त्येव। ननु कर्मफलेन बन्धः एव भवेत्। कर्म अनुतिष्ठति चेत् कर्मणि कर्म अनुगुणं बन्धः एव खलु भवेत्। विजयत्वक्ति न कर्म लिप्यते नरे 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 नाम कस्मिन् मुमुक्षौ कर्म न लिप्यते। उक्तं कर्म निष्कामं कर्म फलाभिसन्धिरहितं कर्म न लिप्यते। न बन्धाय भवति, तस्य लेपनमेव न भवति कर्मणः। कुतः? फलाभिसन्धिर्नास्ति। अतः फलं लक्ष्यं चेत् तदानीं फले सम्बन्धो अस्ति, अतः तत्र बन्धः भवति। फले सम्बन्धः एव नास्ति तदानीं तु तत्कर्म बन्धाय न भवति। अतः कुर्वन्नेव जिजीविषेत्, परन्तु फलाभिसन्धिरहितं नित्यनैमित्तिकप्रायश्चित्तादिरूपं निखिलमपि कर्म अनुतिष्ठेत्। वस्तुतः कर्मस्वरूपपर्यालोचनायां यत्किञ्चिदपि यागादिकं कर्म सर्वतनोः परमात्मनः आराधनमेव। बुभुक्षाव्याकुलान्तःकरणात् न जानन्तीत्येतावता न वस्तुस्वरूपं व्याह्येत। तत्स्वरूपतः कर्म कस्यापि न बन्धाय। बुभुक्षोः रागवशात् तु बन्धः, तदुपाधिकं तु बन्धकत्वं कर्माणि न स्वरूपतः इत्यभिप्रायेण न लिप्यते नरे इति यावज्जीव निर्देशोऽपि सुसङ्गतः। कर्मस्वरूपपर्यालोचनायां कर्म इत्यायाति चेत् निखिलं परमपुरुषस्य तनुः शरीरमिति चेत् कर्मापि तनुः, कर्म अनुष्ठानमिति चेत् कर्म आराधनमिति चेत् भगवतः एव तनोः शरीरस्य अनुष्ठानं खलु, अनुसन्धानं खलु। यस्य कस्यापि सेवा परमपुरुषसेवा एव। अतः जनता जनार्दनसेवा इत्यपि लोके व्यवहारः क्रियते। प्रकृतिसेवा अपि जनार्दनसेवा, भवत्सेवा तस्य सेवा, एतस्य सेवा। सामान्य अचेतनवस्तुनः सेवा अपि भगवत्सेवा एव भवति। गोमहिषादीनां सेवादिकमपि भगवत्सेवा एव। यतोहि भगवानेव एतत् शरीरेण अत्र निवसति। अतः तस्य तनुरूपेण विद्यमानत्वात् सर्वतनोः परमात्मनः एव आराधनं। परमात्मा सर्वतनुः, तर्हि कर्मतनुः अपि तस्यैव आराधनं। बुभुक्षा व्याकुलान्तःकरणा न जानन्ति। एतत् सर्वमपि परमपुरुषस्यैव आराधनम् इत्येवं रूपेण सर्वे न जानन्ति, केचन एव जानन्ति। के न जानन्ति इति चेत् येषां कृते व्याकुलता वर्तते, येषां कृते बुभुक्षा वर्तते। बुभुक्षा व्याकुलानां कृते एतन्न भवति। अतः बुभुक्षा व्याकुलान्तःकरणाः एतत् न जानन्ति। तद्भिन्नास्तु मुमुक्षवः एतदेव परमात्मतनुः इत्येवं रूपेणैव जानन्ति। अतः परमात्मा आराधनमेव कर्माराधनं, कर्मानुष्ठानं। तच्छरीरस्य आराधनं, तत्तनुः आराधनं
इत्येतावता न वस्तुस्वरूपं व्याहन्येत। अतः कर्मानुष्ठानं चेत् भगवदनुसन्धानमेव खलु। तत्स्वरूपतः कर्म कस्यापि न बन्धाय। सत्यं कर्म तु परमपुरुषस्य शरीरं तत्तनुः, अतः कर्म तु कस्यापि बन्धाय न भवति। कर्म कस्यापि बन्धाय न भवति, कर्म तस्यैव बन्धाय भवति यः बुभुक्षुः भवति। यस्य कृते रागः तत्कृते एव बन्धाय। यस्य कृते कर्मणि रागः नास्ति, अनुरागः नास्ति, कर्मणि भोगेच्छा नास्ति, तर्हि सः रागाय न भवति, कामाय न भवति। अतः वदन्ति बुभुक्षोः रागवशात् तु बन्धः भवति, तदुपाधिकं तु बन्धकत्वं कर्मणः। अतः कर्मणः बन्धकत्वम् इत्येतत् रागौपाधिकं। कर्मणः बन्धकत्वं रागौपाधिकं कुतः? सः बुभुक्षुः अतः। भोक्तुमिच्छावतः योऽयं रागः वर्तते, तद् रागवशात् कर्म बन्धकं भवति। अतः कर्म कुर्वन् एषः पुनः बन्धाय एव भवति। अतः स्पष्टयन्ति न स्वरूपतः इत्यभिप्रेत्य न कर्म लिप्यते नरे। स्वरूपतः कर्म न लिप्यते। कर्मणि बन्धकत्वं नास्ति। कर्म रागवशं भवति चेत्, भोगस्य कारणेन रागवशकं भवति चेत् कर्म बन्धकं भवति। अतः न कर्म लिप्यते नरे। नरः इति सामान्यनिर्देशोऽपि सुसङ्गतः। न कर्म लिप्यते नरे। तदिदं गीता तात्पर्यचन्द्रिकायां सुव्यक्तम्। एतत् सर्वं विचारविमर्शादिकं श्रीमद्भगवद्गीतायाः छान्दोग्य चन्द्रिकाव्याख्यायां तदिदं गीता तात्पर्यचन्द्रिकायां सुव्यक्तम्। तदग्रे परमतानुगुणत्वेन रूपेण कर्म परित्यागं कुर्वन्ति खलु। मुमुक्षुः भवति चेत्, मोक्तुमिच्छावान् परमहंसो भवति चेत्, दण्डसन्न्यासादिकं स्वीकरोति चेत्, सन्न्यासादिकं कृत्वा काषायाम्बरादिकं दण्डादिकम् उपयुज्य भवति चेत्, तदानीं तेन क्रियमाणमपि बन्धाय भवेत्। अतः स्पष्टयन्ति परमताभिप्रायेण तु एतस्य मन्त्रस्य अन्वयः योग्यरूपेण न भवति। अतः तत्परमतस्य खण्डनप्रकारः अग्रे विवेच्यते। अधर्मपरमतखण्डनं धीकर्मणोर्विरोधं शैववदधिकसम्पत्
अधिकम्प्याम अविकम्प्यमाकलय्यात्र धीकर्मणोर्विरोधं आकलय्यात्र अधिकृत्यानात्मविदां विहितं कर्मेदि केचिदाचक्षुः आत्मविदामनुरूपे संन्यासे किन्न कर्मलेशो वा धीकर्मणोर्विरोधं कथमविचाल्यस्त एव जानन्ति। अस्तु, तदग्रिमे मध्ये आरोपयामः। जय श्री